Jai Shri Krishna. The 16th Dashakam is composed in the Vrittam called Vasanta Tilaka. It has 14 letters in each pada. दक्षो विरिञ्चतनयोऽथ मनोस्तनूजां लब्ध्वा प्रसूतिमिह षोडश चापकन्याः धर्मे त्रयोदश ददौ पितृषु स्वधां च स्वाहां हविर्भुजि सतीं गिरिशे त्वधंशे मूर्तिर्हि धर्मगृहिणी शुशुवे भवन्तं नारायणं नरसखं महितानुभावं यज्जन्मनि प्रमुदिता कृततूर्यघोषाः पुष्पोत्करान् प्रवृषुर्नुनुवुः सुरौघाः दैत्यं सहस्रकवचं कवचैपरीतं साहस्रवत्सरतपः समराभिलव्यैः पर्यायनिर्मिततपः समरौ भवन्तौ शिष्टैककङ्कटममुन्यहतां सलीलम् अन्वाचरन्नुपदिशन्नपि मोक्षधर्मं त्वं भ्रातृमान् बदरिकाश्रममद्यवात्सीः शक्रोऽथ ते शमतपोबलनिस्सहात्मा दिव्याङ्गना परिवृतं प्रजिगायमारम् कामो वसन्तमलया नीलबन्धुशाली कान्ताकटाक्षविशिकैर्विकसद्विलासैः विद्यन्मुहुर्मुहुरकम्पमुदीक्ष्य च त्वां भीरुस्त्वयाथ जगदे मृदुहासभाजा भीत्यालमङ्गजवसन्तसुराङ्गनावः मन्मानसं त्विह जुषध्वमिति ब्रुवानः त्वं विस्मयेन परितस्तुवथामथैषां प्रादर्शयस्व परिचारककातराक्षीः सम्मोहनाय मिलिता मदनाधयस्ते त्वद्दासिका परिमलै किल मोहमापुः दत्तां त्वया च जगृहुस्त्रपयैव सर्वस्वर्वासि गर्वशमनीं पुनरुर्वशीं ताम् दृष्ट्वोर्वशीं तव कथाञ्च निशम्य शक्रः पर्याकुलो जनिभवन्महिमावमर्शात् एवं प्रशान्तरमणीयतरावतारात् त्वत्तोऽधिको वरद कृष्णतनुस्त्वमेव दक्षस्तु धातुरतिलालनया रजोन्दः नात्याधृतस्त्वयि च कष्टमशान्तिरासीत् येन व्यरुन्धस भवत्तनुमेव शर्वं यज्ञे च वैरपिशुने स्वसुतां यमानीत् क्रुद्देशमर्दितमकः स तु कृत्तशीर्षः देवप्रसादितः राधतलब्धजीवः त्वत्पूरितक्रतुवरः पुनरापशान्तिं सत्वं प्रशान्तिकर पाहि मरुत्पुरेश. Thanks for watching. Let's continue the spiritual journey. Jai Shri Krishna.